केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। या सृष्टिस्रष्टुराद्या वहति विधिहुतं याह वीर्या च होत्री ये त्वे कालं विधत्त श्रुतिविषयगुणा या व्याप्य विश्वं यामाहुः सर्वबीजप्रकृतिरित्येया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः। तृतीयाङ्कः प्रवर्तते। तत्र नद्याः तीरे शकुन्तला विरहतापतप्ता तिष्ठति। तत् शुश्रूषार्थं सखी प्रियंवदा शकुन्तला च वर्तेते। राजा अपि वार्तामिमां श्रुत्वा सोपि शकुन्तला विरह कातरितः सन् तत्र समागतः पातपान्तर्हितः तिष्ठति। शकुन्तलायाः तापस्य कारणं ज्ञातु कामः। तस्मिन् अवसरे अनसूया प्रियंवदाभ्यां सह शकुन्तलायाः संवादः प्रवर्तते। तदा शकुन्तला कथयति, तद्यदि वाम् अनुमतं तदा तथा वर्तेथां यथा तस्य राजर्षेः अनुकम्पनीया भवामि। विरहिता शकुन्तला सख्यौ वदति। तत् तस्मात् कारणात् यदि वाम् अनुमतं, वाम् युवयोः अथवा युवाभ्याम् अनुमतं मम अनुरागः दुष्यन्ते राजनी विद्यमानः मम अनुरागः अनुमतः सम्मतः युवाभ्यामपि यदि सम्मतः तर्हि तथा वर्तेथाम् इति द्विवचनं वर्तेथाम् तथा मध्यमपुरुषे द्विवचनं तथा युवां वर्तेथाम्। कथं तस्य राजर्षेः यथा अनुकम्पनीया भवामि। तस्य राजर्षेः यः राजर्षिः मत्प्रियः तस्य राजर्षेः अनुकम्पनीया अहं स्यां भवामि। अनुकम्पनीया दयापात्रं करुणापात्रम् अहं यथा स्यां तथा युवाभ्यां कार्यं कर्म कर्तव्यम्। कथं कर्तव्यं? राजर्षिः निवेदनीयः। सोऽपि राजर्षिः मयि अनुरागं प्रकाशयेत्। तथा सति तत् औचित्यं भजते, योग्यतां भजते। मम अनुरागसमः तस्यापि अनुरागः। तस्मात् तदा आवयोः मैत्री, मम विरहतापस्य शमनं सिद्ध्यति। अतः यदि युवयोः अपि अयं विषयः सम्मतो वर्तते तर्हि युवाम् एवं वर्तेथाम्। सोऽपि राजा मयि अनुकम्पां प्रकटयेत्। तथा युवयोः व्यवहारः स्यात्। अन्यथा यदि युवाम् एवं न कुरुतः तर्हि अवश्यं मे तिलोदकं सिञ्चतम्। अवश्यं मे मम तिलोदकम् इत्युक्ते मरणं प्राप्नोमि इत्यभिप्रायः। मम तिलोदकं सिञ्चतम्। तिलोदकं कदा दीयते? यदा मरणं प्राप्यते, मरणं प्राप्नोति जीवः, तर्हि मृतस्य खलु तिलोदकप्रदानं। तिलोदकेन तर्पणं क्रियते मृतस्य। तर्हि तिलोदकं सिञ्चतम् इत्यस्य आशयः कः? मम मरणमेव भविष्यति इति। यदि राजर्षिः मयि अनुकम्पां न आवहति
राजर्षिः मयि अनुकम्पां यथा वहेत् तथा युवयोः कार्यं न भवेत् तर्हि अहं म्रिये इति। तदा राजा निश्चिनोति नूनम् एषा शकुन्तला मयि अनुरक्ता अस्ति इति संशयच्छेदि वचनम्। अनया शकुन्तलया उक्तं वचनं मम संशयच्छेदि, मम संशयं छिनत्ति। ममापि तद्विषये संशयः आसीत्, शकुन्तलायाः मयि अनुरागः अस्ति वा न वा, अस्ति चेत् कियान् अनुरागः अस्ति इति विषये ममापि संशयः आसीत्। इदं तस्याः वचनं श्रुत्वा इदानीं मम निश्चयो जातः इति आशयेन कथयति। इदं वचनं संशयच्छेदि, संशयस्य छेदनं शीलम् अस्य इति संशयच्छेदि। तर्हि संशयनिवारकम् इत्यर्थः। मम संशयस्य निवारकमस्ति अस्याः शकुन्तलायाः इदं वचनम्। इतः परं राज्ञः दुष्यन्तस्य शकुन्तलायाः मयि अनुरागो अस्ति वा न वा इति विषये तस्य राज्ञः, नाम स्वस्मिन् अनुरागः अस्ति वा न वा इति विषये तस्य राज्ञः संशयो नास्ति। प्रियं वदामि, जनान्तिकम् आपस् में इत्यर्थः। जनान्तिकं परस्परं अनसूयां प्रति कथयति। हे अनसूये, दूरगतमन्मथा अक्षमा इयं कालहरणस्य, यस्मिन् बद्धभावैषा सललामभूतः पौरवाणां, तद्युक्तमस्याः अभिलाषः अभिनन्दितुम्। दूरगतमन्मथा इयं, दूरगतः मन्मथः यस्याः सा दूरगतमन्मथा, नाम मन्मथः बहुदूरं स्वव्यापारम् अकरोत् अस्यां शकुन्तलायाम्। अनुरागः न आरम्भावस्थायां वर्तते, अपि तु प्रौढावस्थायां वर्तते अनुरागः इत्याशयः। सिञ्चतं मे तिलोदकम् इति यदा वदति तर्हि मन्मथस्य अन्तिमावस्था इत्यवगन्तव्यं। कामदशाः दश भवन्ति इति उच्यते। कामदशाः, कामावस्थाः दश भवन्ति। नयनप्रीतिः प्रथमं, चित्तासङ्गस्ततः अर्थसङ्कल्पः, निद्राच्छेदः, तनुत विषयनिवृत्तिः, त्रपानाशः, उन्मादः, मूर्छा, मृतिः इत्येता स्मरदशा दशैव स्युः इति दशस्मरदशाः कामावस्थाः भवन्ति। इदानीं तिलोदकसेचनपर्यन्तं यदि राजर्षिः न प्राप्यते तर्हि अहं म्रिये इति मरणचिन्तापर्यन्तम् अस्ति शकुन्तलायाः अवस्था इत्युक्ते स्मरः शकुन्तलायां बहु व्यापारम् अकरोत्। शकुन्तला स्मरेण दूरं नीता अस्ति इति अनसूयां प्रति प्रियं वदा कथयन्ती वर्तते। दूरगतमन्मथा अक्षमा इयं कालहरणस्य, इयं शकुन्तला दूरगतमन्मथा वर्तते। दूरगतः मन्मथः यस्याः सा दूरगतमन्मथा शकुन्तला वर्तते। अतः कालहरणस्य अक्षमा अस्ति। कालहरणं, वृथा कालयापनं सोढुं न शक्नोति एषा। कालहरणस्य अक्षमा वर्तते। कालहरणं सोढुं न शक्नोति एषा। झटिति सत्वरं सपद्येव यथा राजर्षिः शकुन्तलायाः अभिमुखः स्यात् तथा उचितं व्यवहर्तव्यम् आवाभ्याम् इति तस्य अभिप्रायः। यस्मिन् बद्धभावा एषा सललामभूतः पौरवाणाम्, यस्मिन् राजर्षौ दुष्यन्ते
बद्धभावा एषा शकुन्तला वर्तते। बद्धभावा बद्धः भावः यया सा बद्धभावा। बद्धभावा इत्युक्ते अनुरक्ता। तर्हि यस्मिन् राजर्षौ अनुरक्ता वर्तते सः पौरवाणां ललामभूतः राजर्षिः। सः असामान्यः, पौरवेषु श्रेष्ठः, ललामभूतः श्रेष्ठः। तर्हि पौरवेषु पुरुवंशीयेषु राजसु श्रेष्ठः सः वर्तते, राजर्षिः। अतः उचिते जने एव अथवा योग्ये जने एव शकुन्तलायाः अनुरागः प्रवर्तते इति तद्युक्तम् अस्याः अभिलाषः अभिनन्दितुं। तस्मात् कारणात् अस्याः शकुन्तलायाः अभिलाषः, इच्छा, अनुरागः, राजर्षेः दुष्यन्तस्य प्राप्तिरूपा इच्छा, अभिलाषः अभिनन्दितुं युक्तम्, अभिनन्दितुं योग्यः वर्तते, अभिनन्दनीयः अस्ति। न गर्हणीयः न वा निन्दनीयः शकुन्तलायाः अभिलाषः। पुरुवंशीयश्रेष्ठे राजनी राजर्षौ दुष्यन्ते प्रकटितानुरागा एषा वर्तते इत्यतः शकुन्तलायाः अनुरागः अभिनन्दनीयो वर्तते, अभिनन्दनीयो वर्तते, माननीयो वर्तते इति। उपादेयः इति अनसूया। तथा यथा भणसि, तथा यथा भणसि, यथा भणसि तथा। नाम भवत्या यदुक्तं तत् साधु। स्वाभिप्रायमपि नाम स्वसम्मतिमपि अनसूया प्रियंवदायाः वचनेन सह प्रकटयति। स्वसम्मतिरपि अत्र सूचिता अनसूयया। प्रियंवदा प्रकाशं कथयति। सखी दिष्ट्या अनुरूपस्ते अभिनिवेशः। दिष्ट्या भाग्यवशात् अनुरूपः ते तव अभिनिवेशः। अभिनिवेशः वरः, उचितः अभिनिवेशः। अनुरूपः योग्यः इत्यर्थः। रूपं रूपम् अनुरूपम् इत्युच्यते खलु। रूपानुगुणमस्ति, स्वस्वभावानुगुणम् अस्ति वरस्यापि। स्वस्वभावानुगुणः वरस्यापि स्वभावः। विवाहश्च विवादश्च समयोरेव शोभते। विवाहः द्वयोः स्त्रीपुंसयोः समानयोः शोभते। स्त्री स्त्रियां पुनः पुरुषे च रूपं वयः वित्तं विद्या सनातता कुलम् इत्यादयः धर्माः समानाः भवेयुः। तथा यदि विलोकयामः तव अनुरूपः वरः दुष्यन्तः इति तस्य वचनस्य आशयः। तत्समर्थयते वाक्यान्तरेण प्रियंवदा। सागरमुज्झित्वा कुत्र वा महानदी अवतरति। सागरं परित्यज्य समुद्रं विहाय अन्यत्र महानदी कुत्र प्रविशति भो? महानदी कुत्र पर्यवस्यति, कुत्र समाप्तिं याति, कुत्र अवतरणं प्राप्नोति? महानदी वहन्ती समुद्रे खलु, समुद्रगामिनी भवति। अतः नद्याः समुद्रगामिनी इति, सागरगामिनी इति नामान्तरं। महानदी समुद्रमेव प्राप्नोति। यथा महानदी समुद्रमेव प्राप्नोति तथा समुद्रतुल्यं राजर्षिं महानदीतुल्या भवति प्राप्ता। कः इदानीं सहकारमन्तरेण अतिमुक्तलतां पल्लवितां सहते। अन्यदपि वाक्यं तत्समर्थनाय ब्रवीति प्रियंवदा। कः इदानीं सहकारम् अन्तरेण, सहकारः आम्रवृक्षः, आम्रवृक्षम् अन्तरेण, आम्रवृक्षं विना अतिमुक्तलतां पल्लवितां सहते। सहकारं विना लतां, अतिमुक्तलतां पल्लवितां
पल्लवितां पल्लवेन युक्तां अतिमुक्तलतां न प्रौढलतां सहकारेण विना तिष्ठन्तीं कः वा सहते, कोऽपि जनः न सहते। प्रौढलता चेत् सहकारवृक्षेण एव सह, सहकारवृक्षेण सहैव सा लता तिष्ठेतिति सर्वोऽपि इच्छति। को वा जनः सहकारं विना एषा लता तिष्ठतु, प्रौढा लता पल्लविता लता तिष्ठतु इति को वा जनः चिन्तयति? कोऽपि जनः तथा न चिन्तयति। सर्वोऽपि जनः चिन्तयति एषा प्रौढलता सहकारवृक्षेण सह वर्धताम् इति। अत्र सहकारवृक्षतुल्यो भवति राजा दुष्यन्तः, पल्लविता प्रौढा लता भवति, लता तुल्या भवति शकुन्तला। तर्हि शकुन्तला योग्येन राजर्षिणा दुष्यन्तेन सह वर्तताम् इति अभिप्रायेण इदं वाक्यान्तरमभिप्रायं वदा अत्र ब्रवीति। अत्र मालारूपेण एवं दृष्टान्तद्वयं दत्तं। तदा राजा वदति किमत्र चित्रं यदि विशाखे शशाङ्कलेखाम् अनुवर्तेते। अत्र किमाश्चर्यं, द्वेऽपि सख्यौ शकुन्तलायाः वृद्धिमेव कामयमाने अत्र इत्थं वदतः। तयोः सख्यौ शकुन्तलायां अथवा सख्यां शकुन्तलायां विद्यमानस्नेहं दृष्ट्वा राजा कथयति किमत्र आश्चर्यं यदि विशाखे शशाङ्कलेखाम् अनुवर्तेते। ज्योतिषविषयः अत्र उक्तः। विशाखे इति विशाखा इति नक्षत्रं, तद् नक्षत्रद्वययुक्तं भवति। नक्षत्राणि 27 सन्ति खलु, तत्र अश्विनी भरणी इत्यादि संज्ञा कृता वर्तते। तत्र एकैकमेव नक्षत्रमिति न मन्यताम्। अश्विनी इत्युक्ते बहूनां नक्षत्राणां गुच्छं समूहः, एवं भरणी, एवं सर्वे 27 अपि नक्षत्राणि अन्य नक्षत्राणि गुच्छानि भवन्ति। बहुनक्षत्रगुच्छम् एकैकम्। अश्विनी संज्ञोपेतम् एकं गुच्छं, भरणी संज्ञोपेतम्, एवं रेवतीपर्यन्तम्। विशाखा इति एकं नक्षत्रम् अस्ति खलु, तत्र नक्षत्रद्वयमस्ति, नक्षत्रद्वयस्य गुच्छं। विशाखा नक्षत्रम् अत्र दृष्टान्तीकरोति। विशाखा नक्षत्रं चन्द्रलेखाम् एव अनुवर्तेते। विशाखा नक्षत्रद्वयं चन्द्रलेखामेव अनुवर्तते। चन्द्रलेखा इत्युक्ते चन्द्रकिरण, शशाङ्कलेख इत्युक्ते चन्द्रकिरणः। विशाखा नक्षत्रं रात्रौ किं करोति? चन्द्रकिरणमेव अनुसरति। चन्द्रकिरणानुसारी भवति नक्षत्रं। तत्र विशाखा नक्षत्रस्थाने प्रियं वदा अनसूया च। यथा विशाखा नक्षत्रद्वयं चन्द्ररेखाम् अनुसरति, शशिलेखाम् अनुसरति, शशिलेखानुसरणमेव तस्य धर्मः भवति नक्षत्रद्वयस्य। तद्वदत्रापि प्रियं वदा अनसूया च शकुन्तलामेव अनुसरतः। शकुन्तलायाः भावानुसारिण्यौ भवतः। शकुन्तलायाः भावः यथा अस्ति तद्विरुध्य नोक्तम् उभाभ्यामपि। शकुन्तलायाः भावम् अनुसृत्यैव ताभ्यां समर्थनं कृतम्। अतः राजा स्टेट्मेण्ट् ददाति। किमिति? यथा विशाखा नक्षत्रद्वयं चन्द्ररेखाम् अनुसरति, तथा विशाखा नक्षत्रद्वये, विशाखा इति स्त्रियाम्, अतः स्त्रीलिङ्गस्यैव साम्यं कविः करोति, स्त्रीलिङ्गपदमेव प्रयुङ्क्ते। चन्द्रलेखा शकुन्तला, चन्द्रलेखा सदृशी। एवं विशाखे
रमा रमे रमा विशाखे शाखसदृशे सदृश्यौ प्रियं वद अनसूये किं कुरुतः शशाङ्कलेखा सदृशीं शकुन्तलाम् अनुसरतः इति तस्य वाक्यस्य आशयः। तत्र आश्चर्यं नास्ति, अवश्यम् अनुसर्तव्यमेव इति। अनसूया कथयति कः पुनरुपायो भवेद् येन अविलम्बितं निभृतं च सख्या मनोरथं सम्पादयावः। सख्याः मनोरथः एवमस्ति, इदानीं सः मयि अनुकम्पनीयः। कथमपि राजर्षिः दुष्यन्तः शकुन्तलायाम् अनुकम्पितः यथा स्यात् तथा यत्नो विधेयः तु युवाभ्याम् इति शकुन्तलायाः आशयः मनोरथः। तर्हि सः आशयः कथं पूरणीयः? राजा यथा शकुन्तलाभिमुखः स्यात् तथा इदानीं कर्तव्यमस्ति। किं करणीयं? विलम्बं विना किं करणीयमस्ति इति अनसूया। कः पुनः उपायः भवेत् येन अविलम्बितं निभृतं च, अविलम्बितं विलम्बेन विना, निभृतं विश्वासपूर्वकं सख्याः मनोरथं सम्पादयावः। सख्याः शकुन्तलायाः मनोरथम् इच्छां सम्पादयावः। इच्छा तु पूर्वोक्ता अस्ति। प्रियं वद कथयति निभृतमिति चिन्तनीयं भवेत्, शीघ्रमिति सुकरम्। निभृतमिति तु अस्माभिः वक्तुं न शक्यते। निभृतं विश्वासपूर्वकं। राजा सविश्वासं शकुन्तलां पश्येदिति तु कथम् अस्माभिः वक्तुं न शक्यते। शीघ्रम् इति तु शीघ्रम् अस्माभिः सम्पादयितुं शक्यते इति अनसूया। कथमिव किमर्थं निभृतमिति वक्तुं न शक्यते? ननु सः राजर्षिः एतस्यां स्निग्धदृष्ट्या सूचिताभिलाषः एतान् दिवसान् प्रजागरकृशो लक्ष्यते। निभृतम् इति चिन्तनीयं भवेत्, शीघ्रमिति सुकरम्। ननु सः राजर्षिः एतस्यां स्निग्धदृष्ट्या सूचिताभिलाषः एतान् दिवसान् प्रजागरकृशो लक्ष्यते। प्रियं वद राजा सत्यमित्थं भूत एवास्मि। निभृतपदस्य कोऽर्थः लिखितः? ओ गुप्तं, विश्वस्तम् इति न, गुप्तम् इत्यर्थः। गुप्तं। तर्हि गुप्तरूपेण एतादृशः व्यवहारः मुक्तरूपेण कर्तुं न शक्यते, गुप्तरूपेण एव कर्तव्यं खलु। एतादृशस्य व्यवहारस्य कश्चन मार्गः भवति। साक्षात् आगच्छ भो दुष्यन्त, शकुन्तला त्वयि अनुरक्ता अस्ति, शक्यते वा? तस्याः अनुरागः अभिनन्दितुं शक्यते वा? त्वया तां प्रणेष्यति वा इति साक्षात् वक्तुं शक्यते वा? न शक्यते। अतः शीघ्रं पुनः गुप्तरूपेण रहस्यरूपेण अयं व्यवहारः कथमपि सम्पादनीयः इति यदा अनसूया वदति तदा प्रियं वद कथयति किमिति तथा रहस्यरूपेण इदं कार्यं सम्पादनीयम् इति वदति भवती। रहस्यरूपेण इति मास्तु, शीघ्रमिति वदतु। शीघ्रं तु इदं कार्यं सम्पादनीयमस्ति। राजा दुष्यन्तः यथा शकुन्तलायाम् अनुकम्पाम् आवहेत् तथा विलम्बः न कर्तव्यः। शीघ्रं यथा सः अनुकम्पाम् आवहेत् तथा कर्तव्यमस्ति। किमर्थं निभृतं गुप्तं रहस्यरूपेण इति मास्तु इति किमर्थं न वदति इति अनसूया तत्र संशयते। तदा प्रियं वद कथयति
ननु सः राजर्षिः एतस्यां स्निग्धदृष्ट्या सूचिताभिलाषः एतान् दिवसान् प्रजागरकृशो लक्ष्यते। राजर्षिः दुष्यन्तः अपि शकुन्तलायां साभिलाषः एव अस्ति। कथं ज्ञायते? एतान् दिवसान् अत्र सः तिष्ठति, अत्यन्तं कृशकायः अपि लक्ष्यते। तस्य शरीरे कार्श्यस्य शकुन्तलायां विद्यमानः अनुरागः एव कारणं, विरहतापः एव कारणम्। अतः स्निग्धदृष्ट्या सः स्वाभिलाषमपि प्रकाशितवान्। शकुन्तलायां सः स्नेहभावं स्नेहदृष्टिं प्रकाशयति। तेन ज्ञायते किमिति, गुप्तं न, इदं मुक्तमेव। तद्दर्शनेनैव शकुन्तलायां सः अनुरक्तः इति विषयः प्रकटितो भवति। दुष्यन्तस्य दर्शनेनैव सोऽपि शकुन्तलायाम् अनुकम्पितः इति तत् दर्शनमात्रेणैव ज्ञायते इत्यतः रहस्यरूपेण वक्तव्यं, कार्यं सम्पादनीयम् इति तु नास्ति। राजा अपि कथयति, सत्यम् इत्थं भूतः एव अस्मि। सत्यम् अनया प्रियं मदया यदुक्तं तत्तु सत्यमेव। इत्थं भूतः एव अस्मि। अहम् इत्थं भूतलक्षणे, अहम् एवमेव भूतः अस्मि, इत्थं भूतलक्षणोऽस्मि, एवमेव अस्मि। यथा तया उक्तं तथा हि। कथमस्मि? इदम् अशिशिरैरन्तस्तापाद्विवर्णमणीकृतम् निशि निशि भुजन्यस्तापाङ्गप्रसारिभिः अश्रुभिः अनभिलुलितज्जाघाताङ्कं मुहुर्मणिबन्धनात् कनकवलयं स्रस्तं स्रस्तं मया प्रतिसार्यते। कार्श्यातिशयः शरीरस्य अनेन पद्येन प्रतिपाद्यते। इदम् अशिशिरैः अन्तः तापात् विवर्णम् अणीकृतं निशि निशि भुजन्यस्तापाङ्गप्रसारिभिः अश्रुभिः अनभिलुलितज्जाघाताङ्कं मुहुः मणिबन्धनात् कनकवलयं स्रस्तं स्रस्तं मया प्रतिसार्यते। निशि निशि इदं अशिशिरैः अशिशिरैः किमस्ति? निशि निशि भुजन्यस्तापाङ्गप्रसारिभिः अशिशिरैः अश्रुभिः अन्तस्तापात् विवर्णमणीकृतम् अनभिलुलितज्जाघाताङ्कं कनकवलयं मुहुः मणिबन्धनात् स्रस्तं स्रस्तं मुहुः मणिबन्धनात् मया प्रतिसार्यते। अन्वयार्थः निशि निशि प्रतिरात्रमित्यर्थः। निशि निशि प्रतिरात्रं भुजन्यस्तापाङ्गप्रसारिभिः शयनकाले भुजे न्यस्त अपाङ्ग भुजे अपाङ्गं विन्यस्य अपाङ्गं नाम मुखम् एवं अपाङ्गं नाम कटाक्षं नेत्रप्रान्तभागः भुजे शयनकाले भुजस्य उपरि मुखं विन्यस्य शयनकारणात् तदपाङ्गं भुजे संलग्नं भवति। अपाङ्गात् किं प्रसरति? निरन्तरं नेत्रजलम् अश्रु प्रसरति।
अतः भुजन्यस्त अपांग प्रसारिभिः कैः अशिशिरैः अश्रुभिः अशिशिरैः इत्युक्ते उष्णैः इत्यर्थः शिशिराः शीतलाः अशिशिराः उष्णाः उष्णैः अश्रुभिः विरहतापवशात् औष्ण्यं नेत्रजलानां तैः उष्णैः अश्रुभिः नेत्रजलैः अंतस्तापात् अंतः विरहतापवशात् विवर्णमणीकृतं मणिः धृतः अलङ्कारार्थं धृतः मणिः विवर्णितः मणेः वर्णः अपि व्यत्यस्तः अनेन किं सूच्यते निरन्तरं प्रतिरात्रं निरन्तरं रात्रिकालात् प्रातःकालपर्यन्तमपि निद्रा नास्ति रोदनमेव इति रोदनं सूच्यते निरन्तररोदनं सूच्यते हा शकुन्तले इति शकुन्तलायाः ध्यानमेव निरन्तरं प्रचलति तेन किं सूचितं भवति प्रजागरत्वं सूचितं भवति पूर्वमुक्तं खलु तया प्रजागरकृशो लक्ष्यते इति प्रजागरः इत्युक्ते निद्राहीनता निद्राहीनतावशात् कृशः लक्ष्यते इति उक्तमासीत् इदानीं तद्धेतुम् उक्तवान् आमां निद्राहीनता एव मम रात्रौ निद्रा एव नास्ति प्रातः पर्यन्तं रोदनमेव अश्रुपातैः अथवा अश्रुभिः मम मणिः अलङ्कारार्थं धृतः मणिः अपि किं वर्णं व्यत्यस्तवर्णो जातः इत्यस्य आशयः तात्पर्यं निद्राहीनोऽस्मि निद्राहीनता अधिका भवति चेत् शरीरे कार्श्यं जायते अतः कृशोऽपि अस्मि आदौ निद्राहीनताम् उपपादितवान् इदानीं कृशताम् उपपादयति अनभिलुलितजाघाताङ्कम् अस्पृष्टजाघाताङ्कयुक्तं जाघातः अपि बहुदिनेभ्यः न क्रियमाणः अस्ति धनुषः उत्तोलनम् अस्ति कदा भवति कुत्रापि योद्धव्यम् अथवा मृगयार्थं गन्तव्यं धनुषः उत्तोलनं भवति धनुषः उत्तोलनमस्ति चेदेव किमस्ति जायाः बन्धनं भवति जायाः बद्धायाः जायाः पुनः पुनः प्रयोगः अस्ति चेदेव हस्ते हस्तः व्रणितो भवति इदानीं जायाः उपयोगोऽपि नास्ति अतः वलयभागः मणिबन्धः वलयो नाम अयं मणिबन्धः नाम हस्तस्य मणिबन्धः अस्पृष्टजाघाताङ्कः जाघातस्पर्शं विना वर्तते तादृशमणिबन्धे विद्यमानं कनकवलयं किं भवति कनकवलयं स्रस्तं पुनः पुनः ततः स्रवति ततः स्लिप् भवति मणिबन्धात् धृतः वलयः पुनः पुनः किं भवति स्रस्यते तत् स्रस्तं वलयं मुहुः मया प्रतिसार्यते पुनः पुनः क्रियते कदा सम्भवति एतत् कृशता भवति चेदेव सम्भवति पूर्वमेव वलयः एव किं बृहदाकारः आसीत् तथा न राजा भवति सः स्वहस्तोचितवलयमेव धरति अतः बृहदाकारं वलयं धृत्वा आगतवान् इति तु न सङ्गच्छते स्वहस्तोचितवलयमेव धरति किन्तु इदानीं विरहतापाधिक्येन शरीरे कार्श्यं जातमस्ति तद्वशात्
धृतः वलयः पुनः पुनः स्रस्यते तत् स्रस्तं वलयं सः पुनः पुनः प्रतिसार्यते वलयं मया प्रतिसारयति इत्युक्ते पुनः पुनः समीकरोति सम्यक् धरति इति एतद् उभयमपि तस्य प्रजागरत्वं पुनः प्रजागरत्वेन शरीरकार्ष्यम् इति उभयमपि अनुभावत्वेन वर्णितं विरहतापस्य शकुन्तलायां विद्यमान अनुरागस्य अनुभावो भवति किं कः अनुभावः भवति प्रजागरत्वं कार्ष्यम् इति ज्ञातं वा अद्य एतावता विषयम् उपसंहरामः शुभं भवतु भाषा संस्कृतम् अतुल भाषा संस्कृतम् सुकृति जनहृति परिलसित शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य मनो